उत्तरं तत्र भक्तकविः प्रियव्रतः कथयति कथं तत्र महाप्रभुः रथत्रयेषु क्षीरापहरा सेवा भवति। तत्सन्निधौ सकललोकसमानधर्मा तुच्चावचो न खलु भेद विभाव नास्ति। तस्मात् स्वयं गजपतिश्च सहर्षमत्र तालध्वजादि रथवृन्दमिहैव मार्ष्टि। गजपति महाराज रथत्रयस्य समार्जनं करोति, जगति वार्तां प्रचारयति। अत्र कोऽपि उच्चः नास्ति, कोऽपि नीचः नास्ति। अत्र भगवतः पुरतः सर्वे समानाः भवन्ति। अतः श्रीजगन्नाथस्य रथयात्रा अपि समाजवादस्य प्रचारं करोति, समाजवादस्य वार्तां प्रसारयति। सर्वे समानाः, एवं च सेवा हि परमो धर्मः। अत्र पश्यन्तु भवन्तः रथे या चारमाल व्यवस्था आसीत्, इदानीं तस्य उन्मोचनं जातम्। इदानीम् अश्वाः प्रतीक्षमाणाः सन्ति, अश्वानां बन्धनं रथे भविष्यति।